प्रधानमंत्री श्री नरेंद्र मोदी गतदिने तमिलनाडु केरल राज्ययोः विविधक्षेत्रेषु नैकासां विकासपरियोजनानाम् आधारशिलां संस्थापयत्। सममेव नैकाः परियोजनाः प्रधानमन्त्रिणा जनेभ्यः समुद्घाटिताः। गतदिवसे पूर्वाह्ने सपादैकादशवादने चेन्नईनगर्यां प्रधानमन्त्री श्री नरेंद्र मोदी विभिन्नानां प्रमुखविकासपरियोजनानाम् उद्घाटनं शिलान्यासं च विधाय अर्जुन इत्याख्यं प्रमुखयोद्धृवाहनं भारतीयसेनाभ्यः समर्पयत्। केन्द्रेण प्रोच्यते यत् देशे साम्प्रतं यावत् 82 लाभार्थिभ्यः कोविड-19 सूच्यौषधवितरणमस्ति कृतम्। मेक्सिको देशाय सम्प्राप्तः भारतीयः सूच्यौषधः। म्यांमारे शासन परिवर्तनं विरुध्य तत्रत्याः जनाः प्रतिबन्धनानन्तरमपि सततं प्रदर्शनं कुर्वन्तः सन्ति। एतद् विरोध प्रदर्शनं सम्प्रति तीव्रतरं जातम्। भारत इंग्लैंडयोः मध्ये द्वितीयनिकषस्पर्धायाः द्वितीयदिवसे भारतेन स्पर्धायामस्यां स्वस्थितिः सुदृढीकृता। स्पर्धायाः अस्याः द्वितीयदिवसे क्रीडा समाप्तो भारतेन द्वितीयपर्याये क्रीडकैकहानिपुरस्सरं 54 धावनाङ्काः समर्जिताः। अभिवादे अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। अस्मिन् अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्री नरेंद्र मोदिना चेन्नई मेट्रो रेलयानस्य प्रथमचरणस्य विस्तारस्य उद्घाटनमपि विहितम्। इत्यनेन वाशर्मेन्पेट् इत्यतः विम्को नगरपर्यन्तं यात्रिसेवापि समारप्स्यते। सममेव प्रधानमन्त्री चेन्नईतः अतिपट्ट क्षेत्रस्य मध्ये चतुर्थ रेलपट्टिकायाः उद्घाटनमपि विहितवान्। प्रधानमन्त्रिणा विल्लुपुरम कडलूर मयिलादुतुरौ तंजावूर मयिलादुतुरौ तिरुवरुवर स्थानेषु एकपक्षीय रेलपट्टिकानुभागस्य विद्युतीकरणमपि समुद्घाटितम्। This project has been completed on schedule despite the global pandemic. The civil construction activities were done by Indian contractors. The rolling stock has been procured locally. This in line with the boost to Atmanirbhar Bharat. सममेव प्रधानमंत्री श्री नरेंद्र मोदी ग्रेड एनिकट नहर प्रणाल्याः विस्तारस्य नवीनीकरणस्य आधुनिकीकरणस्य कृते आधारशिलामपि संस्थापयत्। एतदतिरिच्य श्री मोदी मद्रास IIT संस्थानस्य अनुसंधान परिसरस्य आधारशिलामपि संस्थापयत्। In the words of the famous Tamil poet Avaiyar, Varappu uyara neer uyarum, neer uyara neel uyarum, neel uyara kudi uyarum, kudi uyara kol uyaram, kol uyara kon uyarvan. When water level rises, cultivation rises. People prosper and the state prosper. We have to do whatever we can to conserve water. प्रधानमंत्री श्री नरेंद्र मोदी गतदिने तमिलनाडु केरल राज्ययोः विविध क्षेत्रेषु नैकासां विकासपरियोजनानाम् आधारशिलां संस्थापयत्। सममेव नैकाः परियोजनाः प्रधानमन्त्रिणः जनेभ्यः समुद्घाटिताः। तत्र प्रथमं पूर्वाह्ने सपादैकादशवादने चेन्नईनगर्याम् असौ विभिन्नानां प्रमुखविकासपरियोजनानाम् उद्घाटनं शिलान्यासं च विधाय अर्जुन इत्याख्यं प्रमुखयोद्धृवाहनं भारतीयसेनाभ्यः समर्पयत्। निजसम्बोधने प्रधानमन्त्रिणा
गतवर्षे पुलवामायां हुतिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिः समर्पितः। I am proud to hand over the indigenously designed and manufactured main battle tank Arjun Mark 1A. It also uses indigenous ammunition. Tamil Nadu is already the leading automobile manufacturing hub of India. Now I see Tamil Nadu evolving as the tank manufacturing hub of India. A tank made in Tamil Nadu will be used in our northern border to keep the nation safe. This showcases India's united spirit, Bharat's Ekta Darshan. तमिलनाडोः स्वीय यात्रानन्तरं प्रधानमन्त्री श्री नरेन्द्र मोदी केरलं प्रागच्छत्, यत्र नैकासां विकासपरियोजनानां च आधारशिलां संस्थापयत्। अत्रावसरे प्रधानमन्त्रिणा श्री मोदिना भणितं यत् याः परियोजनाः सम्प्रति समारभत ताभिः परियोजनाभिः भारतस्य आर्थिकवृद्धिः संवर्धयिष्यति। प्रधानमन्त्रिणा मोदिना कोच्च्यां भारत पेट्रोलियम कॉर्पोरेशन लिमिटेड इति समवायस्य प्रोपलिन डेरिवेटिव पेट्रोकेमिकल इति परियोजना राष्ट्राय समर्पिता। अत्र निर्मितोत्पादाः वर्तमानसमये बहिर्देशेभ्यः क्रियन्ते, एवं च एतद्विधानेन प्रायः 40 सहस्रकोटिमितात्मकस्य बहिर्विनिमयस्यापि रक्षणं भविष्यति। प्रधानमन्त्रिणा श्रीमोदिना कोचिनस्य विलिङ्गडन् द्वीपे रोरो इति सेवा समुद्घाटिता। भारतीय अन्ताराष्ट्रिय जलमार्ग प्राधिकरणस्य जलमार्गं तृतीयोपरि बोलगाट्टी विलिङ्गडनयोः मध्ये रोल ऑन रोल ऑफ इति रूपे जलयानं संस्थापयिष्यते। केन्द्रशासिते जम्मूकश्मीर प्रदेशे यः 7 किलोग्राम परिमितं विस्फोटकमेकम् आरक्षिविभागेन जम्मू बसस्थासनात् सम्प्राप्तं। विस्फोटकमिदं सपदि एव निष्क्रियं कृतम्। आतङ्किभिः जम्मूक्षेत्रे बसस्थानकसहितं निकटक्षेत्रेषु विस्फोटकमाध्यमेन आतङ्की घटनायाः योजना विनिर्मिता आसीत्, परं च सुरक्षाभिकरणैः यथासमयम् अनुसन्धाय विरमिता निष्क्रिया कृता च। जम्मूकश्मीरस्य मुख्यारक्षि अधिकारिणा निगदितं यत् सीमपराणाम् आतंकी संघटनानां निर्देशानुसारम् आतंकिभिः दिल्ली सहितेषु नैकेषु क्षेत्रेषु राष्ट्रीय सुरक्षा संवर्धस्य अजित डोवालस्य कार्यालये च पूर्वनिरीक्षणमपि कृतमासीत्। उत्तराखंड राज्ये जलताण्डवस्य अनन्तरम् अद्य सप्तमे दिवसेपि रक्षोद्धारकार्याणि विधीयन्ते। राष्ट्रीय आपद प्रबंधन दलेन तपोवन परियोजनायाः टनल इति भूम्यन्तरे अवरुद्धान् जनान् सुरक्षितुं प्रयत्नो विधीयते। सहैव बैराज मध्येपि अन्वेषणाभियानं प्रारब्धम्। तत्रैव रेणी ग्रामे अन्वेषणाभियानेन साकं वैकल्पिक सेतु निर्माण कार्यमपि प्रचलति। भारतीय जनता पार्टी दलस्य दिल्ली प्रदेश कार्यालये गतदिवसे चिकित्सक प्रकोष्ठेन आय व्यय पत्रकोपरि चिकित्सकैः सह एका सभा समायोजिता। सभायामस्यां प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे प्रस्तुत आय व्यय पत्रकोपरि चर्चा विहिता। भाजपा दलस्य दिल्ली प्रदेश एकांगेन समायोजित उपवेशने राज्यसभा सांसदेन डॉक्टर अनिल जैनेन निगदितं यत् प्रधानमन्त्रिणः नेतृत्वे यत् पत्रकं सम्प्रस्तुतं तेन देशस्य दशा च परिवर्तिता भविष्यति। तेन अस्मिन् पत्रके समुपस्थानां स्वास्थ्य पदक्षेपाणाम् अपि प्रशंसा कृता। देशस्य राष्ट्रीय राजमार्गेषु अद्य प्रवृत्ति सर्वेषु करस्थानकेषु फास्टैग इति अत्याधुनिक कर प्रदान व्यवस्था अनिवार्या भविष्यति। सहैव द्रव्य शुल्क कर प्रदान व्यवस्था समाप्ता जाता। राजमार्ग मंत्रालयेन स्पष्टीकृतं यत् इयं व्यवस्था करस्थानकेषु शुल्क प्रदान व्यवस्थाम् आधुनिकीकरणे प्रतीक्षा समय न्यूनार्थे यात्रिणां सौविध्ये च मूलाधारिता भविष्यति। राष्ट्रीय राजमार्ग शुल्क अधिनियमानुसारेण यदि वाहनं फास्टैग इत्येतद् विना प्राप्येत तर्हि तदर्थं निर्धारित शुल्कातिरिक्तं द्विगुणित शुल्कं प्रदास्यति।
दिल्ल्यारक्षिबलेन टूल किट इति प्रकरणे प्रथमा निगडन क्रियान्वयन प्रक्रिया विहिता। बेंगलुरुतः 21-वर्षीया दिशा रविः आरक्षिबलेन निगडिता। विशेष निरीक्षण विभागानुसारं प्रारम्भिक क्रियान्वयने दिशया भणितं यत् अनया टूल किट मध्ये नैकानि संशोधनानि कृतानि, नैकानि परिवर्तनानि चापि। दिल्ल्यारक्षिबलेन दिल्ल्याः पटियाला हाउस न्यायालये दिशा रविः सम्प्रस्तुता, यतः न्यायालयेन दिशा रविः 5 दिवसीय न्यायिक संरक्षणे सम्प्रेषिता। केन्द्रेण प्रोच्यते यत् देशे साम्प्रतं यावत् 82 लक्षाधिकेभ्यः लाभार्थिभ्यः कोविड-19 सूच्यौषधवितरणमस्ति कृतम्। स्वास्थ्यमन्त्रालयानुसारि कोविड-सूच्यौषधस्य द्वितीयवारं वितरणं पूर्वस्वीकृतेभ्यः जनेभ्यः समारब्धमस्ति। अमुना भणितं यत् द्वितीयचरणे अधुना यावत् 68,600,700,मितेभ्यः स्वास्थ्यकर्मकरेभ्यः कोविड-सूच्यौषधमस्ति सम्प्रदत्तम्। युगपदेव सूच्यौषधभाण्डारणस्य नयनानयन तन्त्रस्य च सुदृढीकरणमपि कथं विधेयमिति परिचर्चितम् अमुना। निर्वाचनायोगेन प्रतिपादितं यत् केरल विधानसभा निर्वाचनदिनाङ्कानां निर्णयः विशु, ईस्टर, रमजान सदृशानां पर्वणां दिनाङ्कं निध्याय सुनिश्चितो भविष्यति। मुख्य निर्वाचनायुक्तेन सुनील अरोड़ा वर्येण निगदितं यत् निर्वाचनदिनाङ्कस्य निर्णयः केन्द्रीय राज्य शिक्षा परिषदः परीक्षानुसारमपि संविधास्यते। निर्वाचनायोगस्य दलमेकं निर्वाचनपूर्वसज्जानां निरीक्षणार्थं केरलस्य 2 दिवसीय यात्रारतम् आसीत्। केन्द्रीय निर्वाचनदलम् अद्य राज्यस्य मुख्य निर्वाचनाधिकारिणा सह चर्चां विधास्यति। म्यांमारे शासन परिवर्तनं विरुध्य तत्रत्याः जनाः प्रतिबन्धनानन्तरमपि सततं प्रदर्शनं कुर्वन्तः सन्ति। एतद् विरोधप्रदर्शनं सम्प्रति तीव्रतरं जातम्। एतन्मध्ये संयुक्तराष्ट्रमानवाधिकारपरिषदा म्यांमारे शासन परिवर्तन विषयकमधिकृत्य चर्चायै अत्यावश्यकं सत्रं समायोजितम्। यद्यपि परिषद म्यांमारे प्रतिबन्धार्थं शक्त्यधिकारपूर्णा न वर्तते, परं मानवाधिकार उल्लङ्घनेषु राजनीतिकस्तरे ध्यानाकर्षणं कर्तुं शक्यते। भारतेन म्यांमारे विधि आधारित शासनार्थम् अनुशंसा कृता, सहैव तत्र निगडित नेतृभ्यः जनेभ्यश्चापि अनुरोधः कृतः। चेन्नईस्थे एम.ए. चिदम्बरम क्रीडा प्रांगणे क्रीड्यमानायाः द्वितीयनिकषस्पर्धायाः द्वितीयदिवसे भारतेन स्पर्धायामस्यां स्वस्थितिः सुदृढीकृता। स्पर्धायाः अस्याः द्वितीयदिवसक्रीडासमाप्तौ भारतेन द्वितीयपर्याये क्रीडकैकहानिपुरस्सरं 54 धावनाङ्काः समर्जिताः। शुभमन गिल क्रीडकैकस्य हानि अनन्तरं रोहित शर्मा, चेतेश्वर पुजारा च अजेयौ स्तः। भारतस्य समाहत्य संवृत्ति 49-200 धावनाङ्कानाम् अभवत्। इतः पूर्वम् इंग्लैण्डवृन्दस्य प्रथमपर्यायः 34-100 धावनाङ्केषु एव समाप्तः। भारतपक्षतः आर अश्विनेन उत्कृष्टं प्रदर्शनं कृत्वा महत्त्वपूर्णं योगदानं प्रदत्तम्। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।